श्रीमद्भगवत गीता द्वादश अध्याय भक्ति योग अर्जुन उवाच एवं सतत युक्ता ते भक्ता स्वापदुपासते जे चाप्यक्षरम व्यक्तं ते सखे जगदीतमः श्री भगवान उवाच मर्यादेशं मनं जे मा नित्ययुक्ता उपासते श्रद्धया परोऽप्येतास्ते मे युक्तौ तममतः जे तु क्षरमनिर्देशमभक्तं प्रजुपासते सर्वत्र गमचिन्तं च कुटस्थमचलं ध्रुवं स्वनियमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्ते संव्यक्त्या सक्तचेतसाम् अभक्ता हि गतिदुःखं देहवभिरवाप्यते जे तु सर्वाणि कर्माणि मयि सन्न्यासमत्परः अनन्यनैव योगेन मां ध्यायन्तो उपासते तेषामहं समृद्धता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मर्यावेशित चेतसां मयैव मनोऽधतस्य मयि बुद्धिः निवेशय निवसिष्यसि मयैव अतोऽर्धं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन तत मामि चाप्तुं धनञ्जय अभ्यासेऽप्य समर्थसि मत्कर्म परमं भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्नोषि कर्तुं मज्जगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयविज्ञानमभ्यासात् ज्ञानदध्यानविशिष्यते ध्यानतकर्मफलत्यागस्य गच्छन्तिरनन्तरम् अधिष्ठा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समं दुःखः सुखः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मर्यापितं मनं बुद्धिः जो मद्भक्तः स मे प्रियः जस्मानन्द बीजते लोका लोकानन्द बीजते च जः हर्षामर्ष भयदभये मुक्तजः स च मे प्रियः अनपेक्ष्य शुचिदक्ष उदासीनं गतव्यथाः सर्वारम्भ परित्यागी जो मद्भक्तः स मे प्रियः जो न हृष्यति न धष्टि न शोचति न क्रान्त्यति शुभाशुभ परित्यागी भक्तिमानं जः स मे प्रियः समः शत्रौ च मित्रे च तथा मानोपमानयः शीतोष्णो सुख दुःखेषु समः संग विवर्जितः तुल्यनिन्दास्तुति मौनी सन्तुष्ट जैन केनचित् अनिकेतः स्थिरमुक्ति भक्तिमानो मे प्रियो नरः जेतु धर्मामृतमितं यथोक्त प्रजुपासते श्रद्धा ध्यानमत्परमा भक्तास्ते तीव मे प्रियः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे पारमहंस्यां संहितायां श्रीकृष्णार्जुन संवादे भक्तियोग नाम द्वादश अध्यायः।